चक्षो सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्य आसीदन्तरिक्षगोचीर्षो द्यौः समवर्तत पद्भ्याम्भो मृत्तिसः श्रोत्रात् तदा लोतामयन्न जत्पुरुषेण हविका देवा यज्ञमतन्वद वसन्तो ज्यासीराजं जिग्महिद्मः शरद्धभिः सप्तास्यासन् परिधयस्त्रीः सप्तसमिधः कृताः देवानतिन्यन्तन्वान अवग्रन्थुरुगं पशुं जज्ञेन जज्ञमयजन्त देवास्तानि धन्मानि प्रथमान्यासन्नते अनागं महिमानः सजन्त चित्रपूर्वे साध्याः सन्ति देवाः संवृतः पृथिव्यैरसाच्चक्षुषकर्मणः समवर्तताग्रे तस्य कुष्ठाद्विदधद्रूपमेति तन्मक्षस्य देवत्वमाजानमग्रे प्रेदाहमेतं मरुगं महान्तमादित्यवर्णन्तमसः परस्तात् तमेव विद्वादिमृत्युमेति नान्यः पन्थः विद्यते अनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्तुर्भुवनानि भ्यः जो देवेभ्यः आतपति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुजाय ब्रह्मणे रुजं ब्रह्मं जनयन्तो देवा अग्रे तद्ब्रुवन्न तस्त्वैवं ब्राह्मणो विद्यातस्य देवा असन्मते श्रेष्ठते लक्ष्मीश्च पत्न्यावहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनोऽव्याप्तम् इषन्निघाणामुम् इघाणसद्वयोगम् इघाण